द्वंद्व पद्धति चतुर्विंशी प्रपद्ये पादुका रूपं प्रणवस्य कलाद्वयं ओतम मितमिदं यस्मिन् अनन्तस्यापि तत्पदं प्रपद्ये पादुका रूपं प्रणवस्य कलाद्वयं ओतम मितमिदं यस्मिन् अनन्तस्यापि तत्पदं मणिपादुकयोर्युगं मुरारेर्मम नित्यं विदधातु मंगलानि अधिकृत्य चराचरस्य रक्षामनुकम्पा क्षमयोरिवावतारः चरणौ मणिपादुके मुरारेः प्रणतां पालयितुं प्रपद्यमानम् विपदामिह दैवमानुषीणां प्रतिकारं युवयोर्द्वयं प्रतीमः मुरभिं मणिपादुके भवत्योर्विहितो नु नमसौ मिथो विभागः भजताम परस्पर प्रियाणाम विरोधाय सुरासुरेश्वराणाम अहितोन्मथनाय संश्रितानाम अलमालोकवशेन शब्दतो वा करयोश्च रथांगपांच जन्यौ मधुहन्तुः पदयोश्च पादुके ये अवधीरित साधु पद्धतीनाम अलसानां मधुवैरि पादुके द्वे इतरेतर साहचर्यमित्थं प्रतिपन्ने इव दैव पौरुषेणः पार्श्वयोः सरसिजा वसुन्धरे पादयोश्च मणिपादुके युवां सन्निकर्षत न चेन्मधुद्विषः किं करिष्यति कृतागसां गणः पादुके भवभयप्रतीपयोर्भावयामि युवयोः समागमम् सक्तयोर्तनुजवैरिणः पदे विद्ययोरिव परावरात्मनोः रङ्गसीमनिरथाङ्गलक्ष्मणश्चिन्तयामि तपनीयपादुके शापदोषशमनाय तत्पदे चक्रवाकमिथुनं कृतास्पदम् मानयामि जगतस्तमोपहे माधवस्य मणिपादुके युवाम् दक्षिणोत्तरगतिक्रमोचिते पद्धति इव मयूखमालिनः रङ्गनाथपदयोरलङ्क्रिया राजते कनकपादुकाद्वयी तद्विभूतियुगलीव तादृशी छन्दतः समविभागमाश्रिता साक्षात्पदं मधुभिदः प्रतिपादयन्त्यौ मानोपपत्तिनियते मणिपादुके द्वे अन्योन्यसङ्गतिवशादुपपन्नचर्याम् आज्ञां श्रुतिस्मृतिमयीमवधारयामि विश्वोपकारमधिकृत्य विहारकालेषु अन्योन्यतः प्रथममेव परिस्फुरन्त्योः दृष्टान्तयन्ति युवयोर्मणिपादरक्षे दिव्यं तदेव मिथुनं दिविशन् निषेव्यम् द्वावेव यत्र चरणौ परमस्य पुंसः तत्र द्विधा स्थितवती मणिपादुके त्वं यत्रैव दर्शयति देवि सहस्रपात्वं तत्रापि नूनमसि दर्शिततावदात्मा पर्यायतो गतिवशान् मणिपादरक्षे पूर्वापरत्वनियमं व्यतिवर्तयन्त्यौ मन्ये युवां महति विष्णुपदे स्फुरन्त्यौ सन्ध्ये समस्तजगतामभिवन्दनीये अश्रान्तसञ्चरणयोर्निजसम्प्रयोगात् अम्लानतां चरणपङ्कजयोर्दिशन्त्यौ मन्ये युवां रघुपतेर्मणिपादरक्षे विद्ये बलामतिबलां च विचिन्तयामि अन्तर्मोहादविदितवतामात्मतत्त्वं यथावत् पद्यामित्थं परिचितवतां पादुके पापलोक्यां नित्यं भक्तेरनुगुणतया नाथपादं भजन्त्यौ निष्ठे साक्षात् स्वयमिह युवां ज्ञानकर्मात्मिकेनः न्यस्तं विष्णोः पदमिह महत्स्वेन भुम्ना वहन्त्योः आम्नायाख्यामविहतगतिं वर्तयन्त्योर्निजाज्ञाम् आसन्नानां प्रणयपदवीमात्मना पूरयन्त्योः द्वैराज्यश्रीर्भवति जगतामैकराज्ये भवत्योः
अप्राप्तानां उपजन यथ संपदां प्राप्तिमेवं संप्राप्तानां स्वयमिह पुनः पालनार्थं यतेथे साक्षाद् रंगक्षितिपतिपदं पादुके साधयन्त्यौ योगक्षेमौ सुचरितवशान् मूर्तिमन्तौ युवां नः बद्धहरिपादयुगलं युगलं तपनीय पादुके युवयोः मोचयति संश्रितानां पुण्यापुण्यमय श्रृङ्खलायुगलं बद्धहरिपादयुगलं युगलं तपनीय पादुके युवयोः मोचयति संश्रितानां पुण्यापुण्यमय श्रृङ्खलायुगलं इति द्वन्द्वपद्धतिः समाप्ता।